लङ्काधिदेवता विजयः। सलम्बशिखरे लम्बे लम्बतो यदसन्निभे सत्त्वमास्ताय मेधावी हनुमान् मारुतात्मजः। निशीलङ्कां महासत्त्वो विवेश कपिकुञ्जरः रम्यकाननतो याड्यां पुरीं रावणपालिताम्। शारदाम्बुदरप्रख्यैर्भवनैरुपशोभिताम् सागरोपमनिर्घोषां सागरानिलसेविताम्। सुपुष्टबलसङ्गुष्टां यथैव विटपावतीं चारुतोरणनिरूह्यां पाण्डुरद्वारतोरणाम्। भुजगाचरितां गुप्तां शुभां भोगवतीमिव तां सविद्युद्घनाकीर्णां ज्योतिर्मार्गनिषेविताम्। मन्दमारुतसञ्चारां यदेन्द्रस्यामरावतीं सातकुम्भेन महता प्राकारेणाभिसंवृताम्। किङ्किणीजालघोषाभिः पताकाभिरलङ्कृताम् आसाद्य सा हृष्टः प्राकारमभिभेदेवान्। विस्मयाविष्टहृदयः पुरीमालोक्य सर्वतः जाम्बूनदमयैर्द्वारैर्वैडूर्यकृतवेदिकैः वज्रस्फटिकमुक्ताभिर्मणिकुट्टिमभूषितैः तप्ताहाटकनिर्व्यूहैराजतामलपाण्डुरैः वैडूर्यकृतसोपानैः स्फाटिकान्तरापांशुभिः चारुसंजवनोपेतैः कमिवोत्पतितैः शुभैः क्रौञ्चबर्हिणसङ्गुष्टैः राजहंसनिषेवितैः तूर्याभरणनिर्घोषैः सर्वतः प्रतिनादिताम्। वस्वोकसारा प्रतिमां तां वीक्ष्य नगरीं ततः कमिवोत्पतितां लङ्कां जहर्ष हनुमान् कपिः। तां समीक्ष्य पुरीं रम्यां राक्षसाधिपतेः शुभाम् अनुत्तमां वृद्धियुतां चिन्तयामास वीर्यवान्। नेयमन्येन नगरी सख्या दर्शयितुं बलात् रक्षिता रावणबलैरुद्यतायुधधारिभिः। कुमुदां गदयोर्वापि सुषेणस्य महाकपेः प्रसिद्धेयं भवेद्भूमिर्मयीं दद्विविधयोरपि। विवस्वतस्तनूजस्य हरेशकुशपर्वणः वृक्षस्य केतुमालस्य मम चैव गतिर्भवेत्। समीक्षतु महाबाहु राघवस्य पराक्रमम् लक्ष्मणस्य च विक्रान्तमभवत् प्रीतिमान् कपिः। तां रत्नवसनोपेतां गोष्ठागारावतंसकां यन्त्रागारस्तनीमृतां प्रमदामिव भूषिताम्। तां नष्टतिमिरां दीपैर्भास्वरैश्च महागृहैः नगरीं राक्षसेन्द्रस्य
ददर्श स महाकपिः हतसा हरिशार्दूलं प्रविशं तं महाबलं नगरीश्वेन रूपेण ददर्श पवनात्मजम् सा तं हरिवरं दृष्ट्वा लङ्का रावणपालिता स्वयमेवोत्थिता तत्र विकृता ननदर्शना पुरस्तात् कपिवर्यस्य वायुसूनोरतिष्ठत मुञ्चमाना महानादमब्रवीत् पवनात्मजम् कस्त्वं केन च कार्येण इह प्राप्तो वनालया कथयस्वेह यत्तत्त्वं यावत् प्राणादरन्ति ते न शक्यं खल्वियं लङ्का प्रवेष्टुं वानरत्वया रक्षिता रावणबलैरविगुप्ता समं ततः हत तामब्रवीद्वीरो हनुमानग्रतस्थितां कथयिष्यामि ते तत्त्वं यन्मां त्वं परिपृच्छसि का त्वं विरूपं नयना पुरद्वारेव तिष्ठसि किमर्थं चापि मां रुद्ध्वा निर्भर्सयसि दारुणाम् हनुमद्वचनं श्रुत्वा लङ्का सा कामरूपिणी उवाच वचनं क्रुद्धा परुषं पवनात्मजम् अहं राक्षसराजस्य रावणस्य महात्मनः आज्ञाप्रतीक्षा दुर्धर्षा रक्षामि नगरीमिमाम् न शक्या मामवज्ञाय प्रवेष्टुं नगरी त्वया अद्य प्राणैः परित्यक्तः स्वप्यस्ये निहतो मया अहं हि नगरी लङ्का स्वयमेव प्लवं गम सर्वतः परिरक्षामि ह्येतत्ते कथितं मया लङ्काया वचनं श्रुत्वा हनुमान् मारुतात्मजः यत्नवान् स हरिश्रेष्ठः स्थितः शैलैवापरः स तां स्त्रीरूपविकृतां दृष्ट्वा वानरपुङ्गवः आबभाषे अथ मेधावी सत्त्ववान् प्लवगर्षभः द्रक्ष्यामि नगरीं लङ्कां साट्टप्राकारतोरणाम् इत्यर्थमिह सम्प्राप्तः परं कौतूहलं हि मे वनान्युपवनानीह लङ्कायाः काननानि च सर्वतो गृहमुख्यानि द्रष्टुमागमनं हि मे तस्य तद्वचनं श्रुत्वा लङ्का सा कामरूपिणी भूय एव पुनर्वाक्यं बभाषे परुषाक्षरम् मामनिर्जित्य दुर्बुद्धे राक्षसेश्वरपालिता न शक्यमद्य ते द्रष्टुं पुरीयं वनराधमा ततः स कपिशार्दूलस्तामुवाच निशाचरीं दृष्ट्वा पुरीमिमां भद्रे पुनर्यास्ये यदागतम् ततः कृत्वा महानादं सा वै लङ्का भयावहं तलेन वानरश्रेष्ठं ताडयामास वेगिता ततः स कपिशार्दूलो लङ्कया ताडितो भृशं ननाद सुमहानादं वीर्यवान् पवनात्मजः ततः संवर्तयामास वामहस्तस्य सोऽङ्गुलीः मुष्टिनाभिजगानैनां हनुमान् क्रोधमूर्छितः स्त्री चेति मन्यमानेन नातिक्रोधः स्वयं कृतः
सा तु तेन प्रहरेण विह्वलाङ्गी निशाचरी पपात सहसा भूमौ विकृताननदर्शना ततस्तु हनुमान् प्राज्ञस्तां दृष्ट्वा विनिपातिताम् कृपां चकार तेजस्वी मन्यमानः स्त्रियं तु ताम् ततो वै वृष संविघ्ना लङ्का सा गद्गदाक्षरम् उवाचा गर्वितं वाक्यं हनूमन्तं प्लवङ्गमं प्रसीद सुमहाबाहो त्रायस्व हरिसत्तमा समये सौम्य तिष्ठन्ति सत्त्ववन्तो महाबलाः अहं तु नगरी लङ्का स्वयमेव प्लवङ्गमा निर्जिताहं त्वया वीरविक्रमेण महाबल इदं तु तथ्यं शृणु वै ब्रुवन्त्या मे हरीश्वरा स्वयंभुवा पुरा दत्तं वरदानं यदा मम यदा त्वां वानरः कश्चिद्विक्रमाद्वसमानयेत् तदा त्वया हि विज्ञेयं रक्षसां द्वयमागतम् स हि मे समयः सौम्य प्राप्तो अद्य तव दर्शनात् स्वयंभूविहितः सत्यो न तस्यास्ति व्यतिक्रमः सीतानिमित्तं राज्ञस्तु रावणस्य दुरात्मनः रक्षसां चैव सर्वेषां विनाशः समुपागतः तत्प्रविश्य हरिश्रेष्ठ पुरीं रावणपालिताम् विधत्स्व सर्वकार्याणि यानि यानि हवांचसि प्रविश्य शापोपहतां हरीश्वर शुभां पुरीं राक्षसमुख्यपालितां यदृच्छया त्वं जनकात्मजां सतीं विमार्ग सर्वत्र गतो यथा सुखम् इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये सुन्दरकाण्डे तृतीयः सर्गः।